अकारान्तः पुल्लिङ्गो द्वितीयशब्दः। प्रथमा, द्वितीयः, द्वितीयौ, द्वितीयाः, द्वितीया, द्वितीयं, द्वितीयौ, द्वितीयान्, तृतीया, द्वितीयेन, द्वितीयाभ्यां, द्वितीयैः, चतुर्थी, द्वितीयाय, द्वितीयाभ्यां, द्वितीयेभ्यः, पञ्चमी, द्वितीयात्, द्वितीयात्, द्वितीयाभ्यां, द्वितीयेभ्यः, षष्ठी, द्वितीयस्य, द्वितीययोः, द्वितीयानां, सप्तमी, द्वितीये, द्वितीययोः, द्वितीयेषु। सम्बोधनं हे द्वितीय, हे द्वितीयौ, हे द्वितीयाः इति।